ईपीजी पाठशालायै सर्वेभ्यः स्वागतम्। अहं राष्ट्रीयसंस्कृतसंस्थानस्य राजीवगान्धीपरिसरे व्याकरणविभागे आचार्यः अस्मि। मम नाम CSSN मूर्ति अस्ति। परिभाषेन्दुशेखरे वारणादाङ्गम्बलीयः इति परिभाषाम् आश्रित्य अद्य पाठः प्रचलति। अत्र मुख्यांशाः: ज्ञापकत्वविषये विरोधप्रदर्शनम्, आकृतव्यूहपरिभाषायाः सामान्यतः अर्थप्रदर्शनम्, अभ्यासस्यासवर्णे इति सूत्रसार्थक्यप्रदर्शनम्, आङ्गवार्णयोः समानकार्यित्वे एव एषा परिभाषा प्रवर्तते इति निरूपणम्, अभ्यासकार्ये स्थानिवद्भावविषये परिष्कारः, अंगशब्दविमर्शः इत्येवमाद्याः विचाराः अत्र प्रस्तूयन्ते। पूर्वस्मिन् पाठे वार्णपरिभाषायाः ज्ञापकत्वविषये प्राचीनानाम् आशयं निराकृत्य सम्पूर्णस्य अभ्यासस्यासवर्णे इति सूत्रस्य ज्ञापकत्वं सप्रमाणं निरूपितम्। अस्मिन् पाठे ततोपि अग्रे परिभाषायाः विचाराः अत्र निरूप्यन्ते। पूर्वम् अभ्यासस्यासवर्णे इति सूत्रस्य वैयर्थ्यमुक्त्वा ज्ञापकत्वम् उक्तम्। इदानीम् अभ्यासस्यासवर्णे इति सूत्रस्य सार्थक्यम् अस्ति इति किञ्चित् प्रदर्श्यते। इदानीम् इयाया इत्यत्र इ ई आ इत्यवस्थायां सवर्णदीर्घः प्राप्नोति, अचो इणिति इत्यनेन उत्तरखण्डस्य धातोः वृद्धिः प्राप्नोति। अनयोः द्वयोः मध्ये सवर्णदीर्घम् अन्तरङ्गं भवति, वृद्धिः बहिरङ्गा भवति। अतः अन्तरङ्गत्वात् सवर्णदीर्घे सति सूत्रं व्यर्थम् इति पूर्वं निरूपितम्। एवमेव येषा इत्यत्रापि इ इष् आ इत्यवस्थायां गुणः प्राप्नोति, सवर्णदीर्घः प्राप्नोति। अनयोः उभयोः मध्ये गुणः बहिर्भूत नल्निमित्तकत्वेन बहिरङ्गः भवति, सवर्णदीर्घः घटकनिमित्तकत्वेन अन्तरङ्गः भवति। अतः अन्तरङ्गत्वात् सवर्णदीर्घे सति अत्र कुत्रापि अभ्यासस्यासवर्णे इति सूत्रस्य प्राप्तिरेव वक्तुं न शक्यते। कुत इति चेत् अत्र अभ्यासस्यैव अभावात्। एवं रीत्या सूत्रस्य वैयर्थ्यमुक्त्वा ज्ञापकत्वं पूर्वं प्रदर्शितं। तथा नास्ति, सूत्रस्य सार्थक्यम् अस्ति इति इदानीं प्रदर्श्यते। अकृतव्यूहाः पाणिनीयाः इति परिभाषा अग्रिमपाठे अस्माकं कृते आगच्छति। अकृतव्यूहाः पाणिनीयाः इति परिभाषायाः सामान्यतः अर्थः एवं भवति: निमित्तं विनाशोन्मुखं दृष्ट्वा तत्प्रयुक्तं कार्यं न कुर्वन्ति पाणिनीयाः इति अर्थः अस्ति। प्रकृते अत्र अकृतव्यूहपरिभाषायाः प्रवृत्तौ निमित्तविनाशसम्भावनापि कारणम् इति स्वीकृत्य अत्र इ ई आ इत्यवस्थायां दीर्घ एव अत्र न भवति इत्युच्यते। कारणं यदि अत्र इ ई आ इत्यवस्थायां यदि
दीर्घः न स्यात् तर्हि वृद्धिः स्यात् इति। एवमेव इ इष आ इत्यवस्थायां यदि दीर्घः न स्यात् तर्हि गुणः स्यात् इति संभावनां स्वीकृत्य अत्र सवर्णदीर्घ एव न भवति। सवर्णदीर्घः न भवति चेत् अभ्यासे इकारः अस्ति, अतः सूत्रं सार्थकमेव भवति। एवं रीत्या सार्थक्यसम्भवे तस्य वैयर्थ्यम् उक्त्वा ज्ञापकत्वं कथं? यदि सवर्णदीर्घः न भवति तदानीम् अभ्यासे इकारः अस्ति, उत्तरखण्डस्य वृद्धौ सति, एवमेव इयेषा इत्यत्र उत्तरखण्डस्य गुणे सति सूत्रं सार्थकमेव। एवं रीत्या सार्थक्यसम्भवे वैयर्थ्यं कथं वक्तुं शक्यते इति पुनः आक्षेपः। तस्य इदम् उत्तरं। वस्तुतः सिद्धान्तरीत्या ग्रन्थकर्तुः आशये एषा परिभाषा नास्त्येव। अकृतयोः पाणिनीयाः इति परिभाषा नास्त्येव इति। भवतां मते नास्ति चेदपि अन्येषां मते परिभाषा अस्त्येव। दीक्षितमते कैयटमते च एषा परिभाषा अस्त्येव। तर्हि तेषां मतरीत्या तु अत्र सूत्रस्य सार्थक्यम् अस्त्येव खलु इति चेत् तेषां mateपि अत्र एवमर्थः परिभाषायाः वर्ण्यते। यत्र अन्तरङ्गकार्यप्रवृत्तियोग्यकालोत्तरमेव तन्निमित्तविनाशबहिरङ्गविधेः प्राप्तिः तत्रैव अकृतयोः पाणिनीयाः इति परिभाषा प्रवर्तते इति परिष्क्रियते। प्रकृते अत्र तावत् अन्तरङ्गशास्त्रं किमस्ति? सवर्णदीर्घशास्त्रमस्ति। तत्प्रवृत्तियोग्यकाले एव बहिरङ्गविधेः वृद्धेः प्राप्तिः अस्ति। अतः अत्र अकृतयोः पाणिनीयाः इति परिभाषा न प्रवर्तते। येषा इत्यत्रापि अन्तरङ्गसवर्णदीर्घप्रवृत्तियोग्यकाले एव तन्निमित्तविनाश बहिरङ्गविधेः पुगन्तलघूपधस्य च इति गुणस्य प्राप्तिः अस्ति। अतः अन्तरङ्गप्रवृत्तियोग्यकालोत्तरं बहिरङ्गविधेः तन्निमित्तविनाश बहिरङ्गविधेः प्राप्तिः यत्र तत्रैव इति नियमात् अत्र समकाले एव अन्तरङ्गसवर्णदीर्घप्राप्ति गुणप्राप्ति समकाले एव बहिरङ्गायाः वृद्धेः प्राप्तिः गुणस्य च प्राप्तिः अस्ति इति मत्वा एतद्विषये असिद्धं अकृतयोः पाणिनीयाः इति परिभाषा न प्रवर्तते इति निश्चीयते। प्रकृते अत्र अन्तरङ्गगुणयोः अन्तरङ्गशास्त्रं सवर्णदीर्घशास्त्रमस्ति। सवर्णदीर्घशास्त्रसमकाले एव या इत्यत्र बहिरङ्गायाः वृद्धेः येषा इत्यत्र बहिरङ्गस्य गुणस्य च प्राप्तिः अस्ति इति मत्वा अत्र अकृतयोः पाणिनीयाः इति परिभाषा न प्रवर्तते। अतः सूत्रम् इदानीं व्यर्थमेव इति। तदनन्तरं पुनः कश्चन आक्षेपः क्रियते। इ आ इत्यवस्थायाम् अन्तरङ्गत्वात् सवर्णदीर्घ एव क्रियताम्। सवर्णदीर्घे सति इ आ इति जातम्। इदानीम् अत्र सवर्णदीर्घः एकादेशः कृतः खलु, तस्य एकादेशस्य अन्तादिवच्चा इत्यनेन पूर्वान्तवद्भावः स्वीक्रियते। पूर्वान्तवद्भावस्वीकारे सति अयम् एकादेशः अभ्यासवद्भवति, तदनन्तरम् उत्तरखण्डवद्भवति। अतः अभ्यासे इकारः अस्ति। तस्य नल् असवर्णाच् परत्वेन अस्ति।
अतः अत्र इदानीम् इयं सम्पादनार्थं सूत्रं चरितार्थम् एवमेव इयेष इत्यत्रापि। तर्हि अत्र काचित् शङ्का उदेति, यदि अत्र इ इत्यस्यैव इयङादेशे सति तदानीम् इय आ इदानीम् इयाय इति रूपं न भवति खलु इति चेत् इयाय इति रूपं न भवति इति अस्माभिः वक्तुं न शक्यते। कारणं वयं लक्षणैकचक्षुष्काः। लक्षणैकचक्षुष्काणाम् एषा गतिः भवति, लक्षणानुसारेण रूपाणि साधयन्ति। अस्माकं कृते अभ्यासस्यासवर्णे इति सूत्रमस्ति, अतः सूत्रानुरोधेन रूपमाश्रित्य सूत्रमिति न, तत्तु लक्षैकचक्षुष्काणां विषयः। अतः रूपं न सिद्ध्यति इति लक्षणैकचक्षुष्कैः अस्माभिः न प्रष्टव्यम्। अतः सूत्रस्य चारितार्थ्यम् अस्त्येव इति। तदनन्तरम् उच्यते इदानीमपि सूत्रस्य सार्थक्यं किञ्चित् प्रकारान्तरेण प्रदर्श्यते। इ आ इदानीम् इ आ इत्यवस्थायां सवर्णदीर्घः कृतः। सवर्णदीर्घे अस्ति इ इति जातं, नलि परे इ आ इति स्थिते इदानीम् इणो यण् इति सूत्रेण अयम् इण् धातुः खलु, इण् धातुत्वात् इणो यण् इत्यनेन यणादेशः प्राप्नोति। अचिस्नुधातुभ्रुवाम् इवोरियङोङौ इत्यनेन इवर्णान्तधातुः अस्ति, अतः अजादिप्रत्ययपरकत्वात् अत्र इयङादेशः प्राप्नोति। इयङादेशः अचिस्नुधातुभ्रुवाम् इवोरियङोङौ इत्यनेन। तदनन्तरम् अचोयिणिति इत्यनेन वृद्धिः प्राप्नोति, नलन्निमित्तीकृत्य वृद्धिः प्राप्नोति। इणोयणि इति यणं बाधित्वा अचिस्नुधातुब्रुवां योरियङोङौ इत्यनेन प्राप्यमाण इयङादेशं बाधित्वा अचिस्नुधातुब्रुवाम् इति सूत्रेण इयङादेशः प्राप्नोति खलु, तमपि बाधित्वा परत्वात् अचोयिणिति इत्यनेन वृद्धिः प्राप्नोति। अचोयिणिति इत्यनेन प्राप्यमाणां वृद्धिं बाधित्वा पुनः अत्र इयं भवतु इत्येतदर्थम् अभ्यासस्यासवर्णे इति सूत्रम्। एवं रीत्या सूत्रस्य सार्थक्यं चारितार्थ्यम् अस्ति खलु इति पुनः आक्षेपः। तस्य इदं समाधानमुच्यते। अभ्यासस्यासवर्णे इति सूत्रे अभ्यासस्य इत्यस्ति। अभ्यासस्य इयं भवति इति कथयामश्चेत् अभ्यासः इति संज्ञा कस्य अस्ति इति किञ्चित् परिशीलयामश्चेत् पूर्वोऽभ्यासः इत्यनेन यत्र द्वित्वं विहितं तत्र तयोः मध्ये पूर्वं यदस्ति तस्य अभ्याससंज्ञा भवति इत्युक्तम्। अतः अभ्यासस्य इदानीं कार्यं भवति असवर्णे अचि इति कथयामश्चेत् तत्र प्रत्यासत्य अभ्यास उत्तरखण्डसम्बन्धि असवर्णवर्ण एव ग्राह्यः। प्रकृते भवता किमुक्तम् इ आ इत्यवस्थायां तत्र नलं स्वीकृत्य भवता उच्यते, नलि विद्यमानम् अकारं स्वीकृत्य। नलि विद्यमानः अकारः अभ्यास उत्तरखण्डसम्बन्धिवर्णः न भवति, अतः अत्र सूत्रं सार्थकं भवति इति वक्तुं न शक्यते। अस्तु तर्हि एवं कथयामः। अत्र तावत् एतादृशः अंशः त्यज्यते। सूत्रसार्थक्यं प्रदर्शयितुं शास्त्रस्य बाधं कल्पयामः इति चेत् तदानीम् उच्यते सूत्रसार्थक्याय शास्त्रबाधकल्पनापेक्षया
शास्त्रसंरक्षणाय सूत्रस्य वैयर्ध्यकल्पनमेव वरम्। अतः सूत्रमिदं व्यर्थमेव भवति, व्यर्थीभूय इमां परिभाषां ज्ञापयत्येव। अतः निस्संशयम् एतत् सूत्रं वारणादाङ्गं बलीयः इति परिभाषायाः ज्ञापकं भवति इति। इतः परम् अन्यः कश्चन विचारः आरभ्यते। इयं परिभाषा आङ्गवार्णयोः समानकारीत्वे एव प्रवर्तते। अङ्गस्य यत्र कार्यं प्राप्नोति तत्रैव वर्णकार्यं प्राप्नोति चेत् तदानीमेव एषा परिभाषा प्रवर्तते इति। यथा इयाय इयेषा इत्यादि स्थलेषु वर्णकार्यमपि इकारस्यैव प्राप्नोति, अङ्गकार्यमपि इकारस्यैव तत्र प्राप्नोति। अतः तत्र वारणादाङ्गं बलीयः इति परिभाषायाः प्रवृत्तिः भवति। एवं रीत्या आङ्गवार्णयोः कार्यत्वे एव एषा परिभाषा प्रवर्तते इति स्वीकारादेव गाते इति रूपं सिद्ध्यति। गाङ् धातुः वादिगणे अस्ति। तस्य लटि प्रथमपुरुषद्विवचने गाङ् ङित्, अतः अनुदात्तङ्गित आत्मनेपदम् इत्यनेन आत्मनेपदं भवति। आत्मनेपदे आतां प्रत्ययः प्रथमपुरुषद्विवचने, तस्य टितात्मनेपदानां टेरे इत्यनेन येत्वे आते इति भवति। गा आते इत्यस्ति। कर्तरि शपु इत्यनेन शप्रत्ययः गा आते इत्यस्ति। इदानीं गा आ इत्यत्र सवर्णदीर्घः प्राप्नोति। आते इत्यत्र विद्यमान आकारस्य आतो ङितः, अतः परस्य ङितामाकारस्य ई स्यात् इत्यनेन इयादेशः प्राप्नोति। अयम् आते प्रत्ययः ङित् भवति। सार्वधातुकम् अपित् सार्वधातुकं ङिद्वत् स्यात् इत्यनेन ङित् भवति। इदानीम् इयादेशः कर्तव्यो वा सवर्णदीर्घः कर्तव्यो वा इति चेत् वस्तुतः अस्माकं प्रक्रियायाम् इदानीं सवर्णदीर्घे गा आ इत्यत्र सवर्णदीर्घे अनन्तरम् आते इत्यत्र सवर्णदीर्घे गाते इति रूपं साध्यते। गा आते इत्यवस्थायां सवर्णदीर्घः प्राप्नोति, इयादेशः प्राप्नोति। तदानीं सवर्णदीर्घकार्यं वार्णकार्यं भवति। द्वयोः वर्णयोः क्रियमाणं कार्यम् अस्ति, वार्णकार्यं भवति। इयादेशः आङ्गकार्यं भवति, अङ्गाधिकारे अस्ति। अतः अनया परिभाषया वारणादाङ्गं बलीयः इति परिभाषया अङ्गकार्यस्य इयादेशस्य प्राबल्ये सति, इयादेशे सति अनन्तरं सवर्णदीर्घे अनिष्टं रूपं स्यात्। अतः तदर्थम् एवमुक्तम् आङ्गवार्णयोः समानकारीत्वे एव एषा परिभाषा प्रवर्तते इति कथनात् अत्र इदानीं समानकार्यत्वं नास्ति। सवर्णदीर्घः गा आ इति उभयोः, इयादेशः प्रत्यये विद्यमानस्य आकारस्य, अतः समानकारित्वाभावात् एषा परिभाषा न प्रवर्तते। समानकारित्वं नाम समानस्थानित्वं, समानस्थानिकत्वाभावात् न प्रवर्तते। अतः अन्तरङ्गत्वात् सवर्णदीर्घे तदानीं अतः परस्य ङितामाकारस्य ई स्यात् इति कथनात् अतः परत्वाभावात् इयादेशः न प्रवर्तते, गाते इति रूपं सिद्ध्यति। अत्र न्यासकारादयः एवं वदन्ति, समाननिमित्तकत्वरूप समानाश्रयत्वे एव अयं न्यायः प्रवर्तते इति न्यासकारादयः वदन्ति।
तत्र ते स्योनः इति रूपम् अत्र रूपसिद्धिः भवति इति प्रदर्शयन्ति। शिवधातोः औणादिके न प्रत्यये शिवु न इत्यवस्थायाम् इदानीं वकारस्य छोस्सूडनुनासिके च इत्यनेन ऊठ् कृतम्। ऊठि सति वकारस्य ऊठि सति सि उ न इत्यस्ति। इदानीम् अत्र यणादेशः प्राप्नोति, गुणः प्राप्नोति। यणादेशस्य निमित्तमस्ति ऊ, ऊकारः, गुणस्य निमित्तमस्ति नकारः। अतः ऊठ् कार्यम् आङ्गकार्यं भवति, यण् कार्यं वार्णकार्यं भवति। यदि अस्याः परिभाषायाः प्रवृत्तिः स्यात् तदानीम् अत्र गुणकार्यम् आङ्गकार्यं भवति, यणादेशकार्यं वार्णकार्यं भवति। वार्णादाङ्गं बलीयः इति परिभाषा यदि प्रवर्तेत तदानीं गुणस्य प्रवृत्तिः स्यात्। अतः इदानीम् एवमुच्यते समाननिमित्तकत्वरूप समानाश्रयत्वेव इति। अतः अत्र इदानीं समाननिमित्तकत्वं नास्ति, गुणस्य निमित्तम् अस्ति न, यणादेशस्य निमित्तम् अस्ति उ। अतः समानस्थानिकत्वम् इति भवदुक्तरीत्या अर्थस्वीकारे अत्र इदानीम् असिद्ध वार्णादाङ्गं बलीयः इति परिभाषायाः प्रवृत्तौ अनिष्टं स्यात्। अतः समान आश्रयत्वमपि अस्माभिः उच्यते। अत्र समानाश्रयत्व अभावात् परिभाषा न प्रवर्तते। अतएव यदा एषा परिभाषा न प्रवर्तते तदानीम् असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया अन्तरङ्गत्वात् यणादेशे अनन्तरं गुणे श्योनः इति रूपं सिद्ध्यति। अतः समाननिमित्तकत्वरूप समानाश्रयत्वे एव एषा परिभाषा प्रवर्तते इति न्यासकारादीनाम् आशयः। न्यासकारादीनाम् आशयं वयं परिशीलयामश्चेत् अत्र यदा इयाय इयेषा इत्यादि स्थलेषु तत्र समान निमित्तकत्वम् अस्ति वा इति परिशीलनीयं। तत्र इ आ इत्यत्र सवर्णदीर्घस्य निमित्तम् अस्ति इकारः, वृद्धेः निमित्तम् अस्ति नल्। तर्हि तत्रापि समाननिमित्तकत्वं नास्ति। एवमेव इयेषा इत्यत्रापि सवर्णदीर्घस्य निमित्तम् अस्ति इ इष् आ इत्यत्र इकारः, गुणस्य निमित्तमस्ति नल्। अतः अत्रापि अस्याः परिभाषायाः अप्रवृत्तौ अन्तरङ्गत्वात् अस्याः परिभाषायाः अप्रवृत्तौ असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा प्रवर्तेत। तथा चेत् सवर्णदीर्घे अनिष्टं रूपं भवति। या इत्यत्रापि येषा इत्यत्र उभयत्रापि अनिष्टे रूपे भवतः। अतः समाननिमित्तकत्वं परिभाषायाः प्रवृत्तौ कारणम् इति न वक्तव्यं। तर्हि स्योनः इत्यत्र इदानीं यदि समाननिमित्तकत्वं न स्वीकुर्मश्चेत् तर्हि स्योनः इत्यत्र दोषः खलु इति चेत् स्योनः इत्यत्र परिभाषा एषा अनित्या, वार्णादाङ्गं बलीयः इति परिभाषा अनित्या इति अग्रे वक्ष्यति ग्रन्थकारः। अतः अनित्यत्वात् अत्र वार्णादाङ्गं बलीयः इति परिभाषा न प्रवर्तते। अस्याः परिभाषायाः अप्रवृत्तौ असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषया व्यवस्था तत्र कर्तव्या इत्याशयेनैव अन्तरङ्गत्वाद्यणादेशः इति भाष्यकारेण उक्तम्। इदानीं ज्ञापनोत्तरमपि इयाय इयेषा इत्यत्र इयं न प्राप्नोति भो इति स्वांशे चारितार्थ्यं नास्ति इति प्रदर्श्यते। कथम्
इति किञ्चित् परिशीलयामः। इदानीम् इ ई आ इत्यवस्थायां भवतु अनया परिभाषया इदानीं वार्णकार्यस्य आङ्गकार्यस्य बलवत्वात् अत्र वृद्धिः कृता, अचयनिति इत्यनेन वृद्धिः कृता। इ ऐ आ इदानीम् ऐकारस्य स्थानिवद्भावः क्रियते। अचः परस्मिन् पूर्वविधौ परनिमित्तः अजादेशः ऐकाररूपा वृद्धिः स्थानिवत् स्यात् इकारवत् स्यात्। स्थानिभूतः यः अच् इकारः ततः पूर्वत्वेन दृष्टस्य अभ्यास इकारस्य इयङादेशे कर्तव्ये। स्थानिवद्भावे सति पुनः अत्र इकार एव अस्ति, सवर्णा चेव परत्वेन अस्ति, अतः इयङ न प्राप्नोत्येव। एवमेव इयेषा इत्यत्रापि इ इष् आ इत्यवस्थायाम् इष् इत्यत्र इकारस्य पुगन्तलघुपदस्य च इत्यनेन गुणः कृतः। इ एष् आ इत्यवस्थायाम् अभ्यासस्यासवर्णे इति इयं करणवेलायाम् अचः परस्मिन् पूर्वविधौ इत्यनेन गुणस्य स्थानिवद्भावे सति परनिमित्तः अजादेशः लघुपदगुणः एकारः स्थानिवत् स्यात् इकारवत् स्यात्। स्थानिभूतः यः अच् एकारः इकारः इति ततः पूर्वत्वेन दृष्टस्य इकारस्य अभ्यासे विद्यमानस्य इकारस्य इयङादेशे कर्तव्ये। तथा चेत् इदानीं सूत्रस्य सार्थक्यमेव नास्ति खलु इति चेत् तस्य समाधानमुच्यते। एवं तर्हि यत्र यत्र एवं गुणवृद्ध्यादिकार्याणि उत्तरखण्डे कृतानि तादृशेषु स्थलेषु सर्वत्रापि भवान् एवं रीत्या अचः परस्मिन् पूर्वविधौ इत्यनेन स्थानिवद्भावेन असवर्णाच्त्वं नास्ति इति वदति चेत् तर्हि सूत्रमेव निर्विषयं भवति। अतः सूत्रारम्भसामर्थ्यादेव अत्र स्थानिवद्भावः न भवति इति अवश्यं वक्तव्यम् इति ग्रन्थकारः अभिप्रैति। तत्र केवलम् अभ्यास उत्तरखण्डे स्थानिवद्भावः न प्रवर्तते इत्येव न, तत्र कश्चित् परिष्कारोऽपि क्रियते। एवम् अभ्यासकार्ये तदुत्तरखण्डादेशस्य अभ्यासकार्यप्रतिबन्धकीभूतं स्थानिवत्वं न इति। प्रकृते अत्र अभ्यासे इयाय इत्यत्र इ ए इ ऐ आ इत्यवस्थायाम् अभ्यासे इयङादेशः कर्तुं वयम् उद्युक्ताः। तदानीम् उत्तरखण्डः यः अस्ति ऐ तत्र स्थानिवद्भावे सति अभ्यासकार्यं स्थानिवद्भावेन न भवति। तथा न, अभ्यासकार्यप्रतिबन्धकीभूतं स्थानिवत्वम् अस्ति, अतः अत्र स्थानिवद्भावः न प्रवर्तते। अतः इयाय इयेषा इत्युभयत्रापि सूत्रस्य सार्थक्यं वक्तुं शक्यते। एतादृश अर्थस्वीकारादेव आरति इति रूपसिद्धिः भवति। अत्र रुधातोः यङ् प्रत्ययः सूचि सूत्रि मूर्त्यर्त्यर्थ्यसूर्णोदिभ्यो यङ् वाच्यः इत्यनेन यङ् प्रत्ययः। यङोचि च इत्यनेन यङः लुक्। इदानीं सनाद्यन्ता धातवः इत्यनेन धातुसंज्ञायां संयङोः इत्यनेन द्वित्वं। तदनन्तरम् अत्र लट् प्रथमपुरुष झिप्रत्ययः। झिप्रत्यये रु रु झि इति स्थिते इदानीम् अभ्यासकार्याणि उरत् इति अत्वं, तदनन्तरं तस्य तत्र हलादिशेषः इत्यनेन लोपः। लोपे सति आ ऋ झि इत्यस्ति। अभ्यासस्य ऋगागमः। ऋगागमे सति अर् ऋ झि इत्यस्ति।
इदानीं झेः अदभ्यस्तात् इत्यनेन अभ्यस्तात् परस्य झेः अदादेशः स्यात् इत्यनेन अदादेशः। अत्र रु इति इत्यस्य अभ्यस्तसंज्ञा अस्ति। उभेभ्यस्तम् इत्यनेन अभ्यस्तसंज्ञायाः सत्वात् झेः अदादेशः। अदादेशे ऋ अति इत्यस्ति। इदानीं ऋकारस्य इदानीं यणादेशे सति ऋ अति ऋ अति इति स्थिते इदानीं रोरि इत्यनेन रेफस्य लोपे यण्निष्पन्नरेफे परे धातौ विद्यमानस्य ऋकारस्य ऋगागमेन आगतः यः रेफः अस्ति तस्य लोपे तदनन्तरम् ऋ अति इति स्थिते ढलोपे पूर्वस्य दीर्घोणः इत्यनेन दीर्घे सति आरति इति रूपं भवति। अत्र ऋ आति इत्यवस्थायां द्वितीयः यः ऋकारस्य द्वितीयखण्डे ऋकारः यः अस्ति तस्य ऋकारस्य यणादेशः कृतः खलु। यणादेशे रेफः आगतः। इदानीं रेफस्य स्थानिवद्भावे सति परनिमित्तः अजादेशः ऋस्थानिकः रेफः स्थानिवत् स्यात् स्थानिवद् भवति ऋकारवद् भवति। स्थानिभूतः यः अच् ऋकारः ततः पूर्वत्वेन दृष्टस्य अकारस्य दीर्घे कर्तव्ये ढलोपे पूर्वस्य दीर्घोणः इत्यनेन दीर्घे कर्तव्ये एवमेव रोरि इत्यनेन रेफलोपे कर्तव्ये। स्थानिवद्भावे सति रूपं न सिद्ध्यति। अतः अस्माभिः किमुक्तम् अभ्यासकार्ये तदुत्तरखण्डादेशस्य तत्प्रतिबन्धकीभूतः स्थानिवद्भावः नास्ति इत्युक्तम्। अत्र स्थानिवद्भावे सति अभ्यासकार्यस्य प्रतिबन्धकत्वं जायते। अतः अत्र स्थानिवद्भावः न भवति। स्थानिवद्भावः न भवति चेत् रेफपरकत्वाद् रोरि इत्यनेन रेफलोपः भवति। ढलोपे पूर्वस्य दीर्घोणः इत्यनेन दीर्घे सति आरति इति रूपं सिद्ध्यति। अत्र वस्तुतः आरति इत्येतद् रूपसाधनार्थम् एवं रीत्या परिष्कारस्य अवसरः नास्ति। एतादृशपरिष्कारं विनापि अत्र आरति इत्यत्र दीर्घः सिद्ध्यत्येव। तत्र कारणं तत्र स्थानिवद्भावः न भवत्येव। नपदान्तद्विर्वचनवरेयलोपस्वरसवर्णानुस्वारदीर्घजश्चर्विधिषु इत्यनेन स्थानिवद्भावः निषिद्धः। तत्र परिगणितेषु दीर्घग्रहणमप्यस्ति। अतः दीर्घविधौ स्थानिवद्भावः निषिध्यते इति स्थानिवद्भावनिषेधादेव तत्र आरति इति रूपं सिद्ध्यति। अतः तदर्थम् एतादृशः परिष्कारः नावश्यकः इति चेत् इति आशयं मनसि निधाय अन्यद् रूपान्तरमपि तत्र प्रदर्शितवान् ग्रन्थकारः नागेशः। अरीर्यात् इति रूपसिद्धिः एतादृशपरिष्कारस्य प्रयोजनम् इति। रुधातोः यङ् रु या इति स्थिते इदानीं यङोचिच इत्यनेन यङः लक्। तदनन्तरं सनाद्यन्ता धातवः इत्यनेन धातुसंज्ञा आशीर्लिङ्लकारे प्रथमपुरुष एकवचने तिप्रत्ययः। तिप्रत्यये रु अनन्तरं यङः लक् कृतं खलु। रु यात् इत्यति यास् सत् यासुट् अनन्तरं तिपः सुटितोः इत्यनेन सुडागमः। सुडागमे सति रु यास् सत् इत्यस्ति। उभयोः सकारयोः आशीर्लिङ्लकारः। अतः स्कोः संयोगाद्योरन्ते च इत्यनेन उभयोः सकारयोः लोपः। लोपे अनन्तरं सनाद्यन्ता धातवः संयङोः इत्यनेन द्वित्वे सति इदानीं रुरु इत्यस्ति। रुरु इति स्थिते रुरु यास् यात् इत्यस्ति। इदानीं अभ्यासस्य उरत् इत्यनेन अत्वं कृतम् अनन्तरं हलादिशेषः कृतः।
अलादिशेषे आ ऋ यात् इत्यस्ति। इदानीम् अभ्यासस्य ऋगागमः ऋगागमे सति अरि ऋ यात् इति स्थिते इदानीम् अरि ऋ यात् इति स्थिते इदानीम् इयङादेशः प्राप्नोति रि इत्यस्य। रि इत्यत्र विद्यमानः इकारः अस्ति खलु, स च अभ्यासे विद्यमानः इकारः अस्ति, तस्य असवर्णाच्च ऋकारः परत्वेन अस्ति, अतः इयङादेशः भवति प्राप्नोति। ऋकारस्य रिङ्स यग्लिङ्षु इत्यनेन शे यकि यादावार्धदादिके परे ऋतो रिङादेशः स्यात् इत्यनेन रिङादेशः प्राप्नोति। इदानीम् अनयोः द्वयोः मध्ये परमस्ति रिङादेशः, अतः परत्वात् रिङादेशे सति अरिर्यात् इति रूपं भवति। अत्र ऋङादेशः यः कृतः तस्य स्थानिवद् इदानीं ऋङादेश अनन्तरं वस्तुतः इयङादेशः न प्राप्नोति अच्परकत्वाभावात्, परन्तु इदानीं स्थानिवद्भावः क्रियते। स्थानिवद्भावे सति अत्र इयङादेशः भवति। अयञ्च स्थानिवद्भावः अभ्यासकार्यप्रापकः अस्ति। अभ्यासकार्यप्रापकत्वात् अत्र स्थानिवद्भावः प्रवर्तते। स्थानिवद्भावः प्रवर्तते चेत् तत्र इयङ् भवति, इयङ् सति अरिरीयात् इति रूपं सिद्ध्यति। एवम् एतादृशस्य परिष्कारस्य अरिरीयात् इति रूपसिद्धिः प्रयोजनम्। इयं परिभाषा वार्ण आङ्गकार्ययोः उभयोः मध्ये आङ्गकार्यस्य प्राबल्यं बोधयति इति अस्माभिः ज्ञातम्। तत्र आङ्गकार्यं कीदृशं भवतु इति चेत् अङ्गोद्देश्यकं कार्यम् आङ्गकार्यम् इत्युक्ते अङ्गस्य इदम् आङ्गं, तत्र इदमर्थः उद्देश्यम्, अङ्गोद्देश्यकं कार्यम् आङ्गकार्यम् इति पूर्वम् उक्तम्। तावदेव न, अङ्गाधिकारपठितं कार्यमपि आङ्गकार्यं भवति इति। अङ्गाधिकारे सर्वाणि कार्याणि अङ्गस्यैव उच्यन्ते इति न, तादृशं कार्यम् अस्ति चेदपि तस्यापि तादृशस्यापि कार्यस्य बलवत्वम् अनया परिभाषया बोध्यते इति। अत एव कुमार्यै इत्यत्र यणुत्तरमाडुक्तः इति। तत्र कुमारी इति शब्दः ईकारान्तः स्त्रीलिङ्गः अस्ति, अतः अस्य यूस्त्रियाख्यौ नदी इत्यनेन नदी संज्ञा अस्ति। तादृशस्य कुमारी शब्दस्य कुमारी इति प्रातिपदिकात् चतुर्थी एकवचने ङे प्रत्यये कुमारी ङे ङकारस्य लसक्वदधिते इत्यनेन संज्ञा भवति, कुमारी ए इति स्थिते इदानीम् आण्नद्याः इत्यनेन नद्यन्तात् परेषां ङिताम् आडागमस्युः इत्यनेन ये इत्यस्य आडागमः भवति। आट् टित् टित्वात् आद्यवयोत्वेन आगच्छति। कुमारी आ ये, इदानीम् आटश्च इत्यनेन वृद्धौ कुमारी ऐ यणादेशे कुमार्यै इति रूपं भवति। अत्र कुमारी आ ए, कुमारी ए इत्यवस्थायामेव इकोयणचि इत्यनेन यणादेशः प्राप्नोति, आण्नद्याः इत्यनेन आडागमः प्राप्नोति। इदानीम् अत्र यदि अस्याः परिभाषायाः प्रवृत्तिः तदानीम् अङ्गाधिकार्यं आट् आङ्गकार्यं भवति, गुणः वर्णकार्यं भवति। अतः इदानीं वस्तुतः प्रथमतः आड् वक्तव्यः, तदनन्तरं एण्, परन्तु भाष्यकारेण यणुत्तरम् आडुक्तम्। अतः अस्याः परिभाषायाः अत्र प्रवृत्तिः नास्ति।
कारणम् आटः अंगाधिकारीयत्वेपि अंगोद्देश्यताकत्वाभावात् न प्रवर्तते। आटः अंगाधिकारीयत्वेपि अंगोद्देश्यताकत्वात् न प्रवर्तते परिभाषा। अतः अंतरंगत्वात् प्रथमतः एण् भवति, तदनन्तरम् आड् भवति। अतः अंगाधिकारपठितसूत्रविहितं यत् कार्यं तत्र अपि एषा परिभाषा प्रवर्तते इति कथनात् एवं रीत्या कुमार्यै इति विषये एणुत्तरम् आडुक्तः इति भाष्यकारवचनं संगच्छते। इयं परिभाषा अनित्या इति पूर्वमेव प्रतिपादितं। कथम् अस्याः परिभाषायाः अनित्यत्वम् इति चेत् छोस्सूडनुनासिके च इति सूत्रस्थ सतुङ् निर्देशात्। छोस्सूडनुनासिके च इति सूत्रार्थः एवमस्ति। सतुक्कस्य छस्य वस्य च क्रमात् शा ऊठ् एतावादेशौ स्तः अनुनासिके क्वौ जलादौ च क्ङिति इति। प्रश्नः विश्नः इत्यादीनि उदाहरणानि भवन्ति। प्रश्नः इत्यत्र प्रच्छ धातुः अस्ति। प्रच्छ धातोः छेच इत्यनेन तुगागमे प्रत् छ इदानीं श्चुत्वे प्रच्छ इति भवति। तस्य यज याचयत प्रच्छरक्षो नङ यज याचयत विच विच प्रच्छरक्षो नङ इति सूत्रेण नङ प्रत्ययः विहितः। नङ प्रत्यये प्रच्छ न इति स्थिते इदानीं नङः अनुनासिकत्वात् तस्मिन् प्रत्यये परे तुग्विशिष्टस्य छस्य स्यादेशे प्रश्नः इति रूपं भवति। एवमेव विच धातोः तुगागमे विच्छ इत्यस्य न प्रत्यये तुग्विशिष्टस्य स्यादेशे विश्नः इति रूपं भवति। अत्र उभयत्रापि इदानीम् अत्र तुग्विशिष्टस्य स्यादेशार्थं सतुग्रहणं कृतम्। इदानीं प्रच्छ न इत्यवस्थायां प्रथमतः अत्र स्यादेशः प्राप्नोति, छे च इत्यनेन तुगागमः प्राप्नोति। तदानीं तुगागमः वर्णकार्यमस्ति छकारे परे, स्यादेशः अङ्गकार्यमस्ति। अतः अनया परिभाषया वारणादाङ्गं बलीयः इति परिभाषया वर्णनिमित्तक तुगपेक्षया अङ्गकार्यस्य स्यादेशस्य बलवत्वबोधने प्रच्छ इत्यवस्थायामेव स्यादेशे ततः परं तुकः प्राप्तिरेव नास्ति। अतः सतुग्विधानं व्यर्थं। तद्व्यर्थीभूय एवं ज्ञापयति एषा परिभाषा अनित्या इति ज्ञापयति। अनित्यत्वे किं भवति? एषा परिभाषा न प्रवर्तते। एषा परिभाषा न प्रवर्तते चेत् अत्र असिद्धं बहिरङ्गमन्तरङ्गे इति परिभाषा प्रवर्तते चेत् अन्तरङ्गत्वात् अत्र छकारस्य छे परे तुगागमः प्राप्नोति। तुगागमे सति अनन्तरं स्यादेशे छकारस्य स्यादेशेपि तुकः श्रवणं स्यात्। तुकः श्रवणं मा भूत् इत्येतदर्थं सतुग्रहणं स्वांसे चरितार्थम्। एवं रीत्या वारणादाङ्गं बलीयः इति परिभाषा परिभाषेन्दुशेखरे विस्तरेण निरूपिता।